अथ श्री सूक्तम् ओम हिरण्यवर्णाम हरिणीम सुवर्ण रजतस्रजाम चंद्राम हिरण्मयीम लक्ष्मीम जातवेदो महावह ताम मो आवह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम हिरण्यम विन्देयंगामश्वं पुरुषानहम् अश्वपूर्वाम रथमध्याम हस्तिनाद प्रबोधिनीम् श्रियं देवीमुपहवये शीर्मा देवी जुषताम् कांसोस्मितां हिरण्यप्राकारामार्द्राञ्ज्वलन्तीं तृप्तान्तरपयन्तीं पद्मे स्थितां पद्मवर्णान्तामिहोपहवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमिं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्यः अलक्ष्मीः उपैतु मां देवसकः कीर्तिश्च मणिना सह प्रादुर्भूतोऽसुराष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलाञ्जेष्ठामलक्ष्मिन्नाशयाम्यहम् अभूतिमसंवृद्धिं च सर्वान्निर्णुदमे गृहात् गन्धद्वारान् दुराधर्षान् नित्यपुष्टां करिषिणीम् ईश्वरीं सर्वभूतानान्तामिहोपहवये श्रियं मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नसियमयीषिः शयतां यशः कर्दमेन प्रजाभूता मयि सम्भवकर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् अपः स्रजन्दुस्निग्धानि चिक्लीत वसमे गृहे नीचदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आर्द्रां यष्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोमावह तां मो आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतङ्गावोदास्योषवान् विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुहूयादाज्यमन्वहम् सूक्तं पञ्चदशरचैं च श्रीकामः सततं जपेत् ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः।